ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं त्वत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नमः सर्वेभ्यः। शुभ बेलुडमठ प्रांगणे अद्य समायोजितायाम् अस्यां सभायां सभापतिपदम् अलङ्कुर्वद्भ्यः पूज्येभ्यः श्रीमत्स्वामी सुहितानन्दमहाराजचरणेभ्यः अस्माकं साष्टाङ्गप्रणामः सादरभ्यर्थना च। उपस्थितेभ्यः सर्वेभ्यः महाराजेभ्यः भक्तेभ्यश्च यथा योग्यं प्रणामादिकं विधीयते। श्रीमत्स्वामी ब्रह्मानन्दमहाराजस्य दिव्यजीवनम् अधिकृत्य अधुना इयं सभा प्रवृत्ता। मदीयो विषयो अस्ति संघगुरुः स्वामी ब्रह्मानन्दः इति। विषयेऽस्मिन् तावत् सरलया संस्कृतभाषया किञ्चिदत्र प्रस्तूयते भवतां समीपे। संहतिशक्तिः संघशक्तिः। तस्य संघस्य केन्द्रे विराजते गुरुः। गुरुशक्त्याः सञ्चारेण संघशरीरं पुष्टिं प्राप्नोति। गुरुशक्तिः शिष्यान् सदैव रक्षति। गुरुभावः ईश्वरस्य एव भावः। अज्ञानमोहाभिष्टं जीवं संसारदुःखात् त्रातुं तथा तं च शान्तिं प्रदातुं च करुणार्द्रस्य श्रीभगवतः तादृशी उद्धारकारिणी मूर्तिरेव गुरुमूर्तिः। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। तस्मात् एतत् कथितुं शक्यते अवताराः एव यथार्थाः गुरवः। गुरुः बृहस्पतिः। गुरुरेव ब्रह्मा विष्णुः महेश्वरश्च साक्षात् ब्रह्म एव। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्री गुरवे नमः। अवतारवरिष्ठः श्रीरामकृष्णदेवः तादृशो गुरुमूर्तिः। अस्य संघस्य प्रकृतो गुरुः तावत् भगवान् श्रीरामकृष्णः। तस्य कृपया जनाः त्वरितं शोकं तीर्त्वा अमृतत्वं प्राप्नुवन्ति। अवतारः यदा मर्त्यभूमिम् अवतरति तदा तेन सह तस्य लीलापार्षदाः अपि आगच्छन्ति। तद्वत् भगवता श्रीरामकृष्णेन सह तस्य मानसपुत्ररूपेण श्रीमत्स्वामी ब्रह्मानन्दमहाराजस्य अपि आगमनं जातम्। ईश्वरकोटिराखालमहाराजोऽपि तेनैव भगवता श्रीरामकृष्णेन लोकशिक्षार्थं चिह्नितः। संघगुरुः वस्तुतः श्रीरामकृष्णदेवस्य अन्या गुरुमूर्तिः। श्रीरामकृष्णसङ्घे ब्रह्मानन्दमहाराजः अस्मासु राजामहाराज अथवा महाराज इति नाम्ना सुपरिचितः। मठप्रतिष्ठातः परं स्वामीजी महाराजः अस्य मठस्य अध्यक्षपदं ब्रह्मानन्दमहाराजाय समर्पितवान्। यतो श्री ठाकुरस्य उक्तिरासीत् सम्पूर्णम् एकं राज्यम् अपि परिचालयितुं समर्थः राखालः। सुदीर्घं कालं यावत् अनया गुरुशक्त्या सः ब्रह्मानन्दमहाराजः संघं परिचाल्य अस्य संघशरीरस्य पुष्टिं साधितवान्।
स्वामीजी महाराजः उक्तवान्, अस्मासु राखालः आध्यात्मिकमार्गे सर्वेभ्यः गरिष्ठः इति। परवर्तिनि काले महाराजस्य सङ्घाध्यक्षकाले एव सा उक्तिः प्रमाणिता जाता इति दरीदृश्यते। श्रीमत् स्वामी प्रेमानंद महाराजः महाराजविषये उक्तवान्, महाराज श्री श्री ठाकुरस्य मानससन्तानः, तस्य महाराजस्य कृपा यदि प्राप्ता स्यात् तर्हि जानीयात् श्री श्री ठाकुरस्य एव कृपा प्राप्ता इति। भक्तानाम् आश्रयरूपेण महाराजस्य भूमिका कीदृशी आसीत् इति विषये समासेन किञ्चिदुच्यते। एकदा स्वामी शारदानंद महाराजेन प्रेषिता एका शोकाकुला बालिका महाराजस्य दर्शनार्थं बलराममन्दिरम् आगता। महाराजं प्रणम्य सा रुदितवती, निवेदितवती तस्याः वेदनवार्ताम्। विवाहानन्तरं सप्ताहद्वयात् परं तस्याः पतिः स्वर्गतः। ततो वर्षात्मकं कालं यावत् भगवत्समीपे सर्वदा प्रार्थनां कृत्वा सा दिवसान् यापयति स्म। श्री श्री ठाकुरः तत्समीपे प्रकटीभूय वर्षानन्तरं ताम् उक्तवान्, मारुदिः, ममो पुत्रो राखालः बाग्बाजारे अस्ति, तन्निकटं गच्छ, सः अवश्यं सहायतं करिष्यति इति। तर्हि सा महाराजस्य दर्शनाय आगता। तद्दिने एव महाराज तस्यै दीक्षां दत्तवान्। अतस्तस्याः शोकभारः लघुः जातः। गुरुः इति नामके निबन्धे श्रीमत् स्वामी ब्रह्मानंद महाराजेन उक्तं, ब्रह्मविद् गुरुः शक्तिसञ्चारपूर्वकं मन्त्रं दत्त्वा शिष्यस्य आध्यात्मिकपथं सुगमं करोति। यावत् शिष्यः ज्ञानं न लभेत तावता गुरुः तत्कृते वर्तमानो भवति, तस्मै सहायताञ्च करोति। तादृश सामर्थ्यवान् गुरुरासीत् अस्माकं प्रियः पूज्य महाराजः। स्पर्शशक्त्या एव देवेन्द्रनाथ बसु महोदयस्य मध्ये परिवर्तनं साधितं तेन। स्पर्शव्यतिरेकेन केवलम् इच्छाशक्त्या अपरेषु धर्मभावजागरणाय समर्थः आसीत् अस्माकं महाराजः। भक्तप्रवरः श्रीगिरीशचन्द्रोऽपि एकदा स्वस्मिन् भक्तिभावस्य किञ्चित् न्यूनताम् अनुभवति स्म। तदा महाराज त्वम् आश्वस्य उक्तवान्, चिन्ता मास्तु, यथा तरङ्गः कदाचित् उपरि गच्छति ततः परम् अधः आगच्छति, तद्वत् भवतः सर्वेषां च मनसः गतिरपि तादृशी। तत्कृते चिन्ता न करणीया। भवतः मनः अविलम्बेन पुनः भवन्तम् उच्चावस्थां प्रापयिष्यति इति। इत्युक्त्वा यदा महाराजो गच्छन् आसीत् तत्क्षणमेव गिरिशस्य मनः पूर्ववत् पुनः सम्यक् भक्तिमण्डितं जातम्। एतादृशी इच्छाशक्ति महाराजमध्ये सर्वदा क्रीडति स्म। एकदा दीक्षाप्रदानात् परं महाराजेन कस्मैचित् शिष्याय भाषितं, यः कोऽपि वा आगच्छतु नाम तस्मै एव दीक्षां प्रदास्यामि, अनया तस्य मङ्गलम् अवश्यं भविष्यति। किन्तु केवलं कृपां कृत्वा एव न विरमति सः। कृपाप्रदानात् परं
तत्कृपाधारणे साधकं योग्यं कर्तुम् अपि प्रयतते स्म। तेन गदितुं गुरुस्तु कृपां कृतवान्। भगवत्कृपया सदिच्छापि जागरिता, सत्सङ्गः अपि जातः। इदानीं स्वस्य मनसः कृपा एव अपेक्षिता। राजा महाराज गुरुरूपेण सङ्घं कथं परिचालयति स्म इति विषये श्रीमत् स्वामी शारदानन्दमहाराजेन उक्तं। महाराज आसीत् अस्माकं परिचालकः, न तु मठाध्यक्षपदस्य कर्तृत्वशक्तिद्वारा, अपि तु प्रेमशक्तिद्वारा। काशीस्थितयोः अद्वैताश्रमसेवाश्रमयोः मध्ये विवादः तेन दूरीकृतः ध्यानजपादिमार्गेण। गुरुशक्तेः अदृष्टपूर्वः विकासः परिलक्ष्यते महाराजस्य मध्ये। एकदा गुरुभावान्वितः सः कमपि शिष्यं भाषितवान्, अस्मिन् जगति गुर्वाश्रितस्य जनस्य अनिष्टकरणे न कोऽपि समर्थः इति। एतादृशं दिव्यघटनाबहुलं जीवनम् अस्माकं प्रियस्य पूज्यस्य श्रीमत् महाराजस्य। सङ्घगुरुरूपेण तस्य महती कृपा सङ्घस्य सर्वासु दिक्षु प्रसारिता। सा कृपा अद्यापि गङ्गाधारावत् प्रवाहिता च। अस्माकं तर्हि किं कर्तव्यम्? अस्माकं केवलम् इदमेव कर्तव्यं, श्रद्धा, गुरुवाक्येषु विश्वासः। महाराजेन गदितं, गुरुकृपया सर्वं भविष्यति न संशयः। गुरुवाक्ये विश्वासं कृत्वा तिष्ठ हि केवलम्। गुरुवाक्ये विश्वासः यदि न स्यात् तर्हि केवलेन मन्त्रेण किमपि भवितुं नार्हति। तस्योपरि भारं प्रत्यर्प्य तिष्ठ। यस्मिन् भारो न्यस्तः तस्य दायित्वज्ञानमस्ति। सः तव विषये त्वत्तः अधिकं चिन्तयति। सः सर्वविपदः त्वाम् अवश्यं रक्षयिष्यति इति। मुण्डकोपनिषदि आम्नातं, तस्मात् आत्मज्ञं ह्यर्चयेद् भूतिकामः। अयि सज्जनाः आगच्छन्तु, शरणागता वयं तं सङ्घगुरुं शिरसा प्रणमामः, प्रार्थयामश्च। अस्माकम् उपरि तस्य कृपा भागरथी सर्वदा प्रवहतु। तस्य पुण्यजीवनस्य अनुस्मरणेन वयं कृतार्था भवेम इति प्रार्थना तेषां परमपूज्यपादानां श्रीमत्स्वामी ब्रह्मानन्दमहाराजानां चरणकमलयोः सर्वेभ्यो नमः। ॐ मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः।